नवनारसिंह मङ्गलाशासनम्। श्रीपराङ्कुशयोगीन्द्र शठारिप्रमुखान् गुरून् मङ्गलाशासनपरान् महिताननिशम् भजे। जगज्जन्मादिलीलाय जगदानन्दहेतवे जगच्चक्षुर्निवासाय श्रीनृसिंहाय मङ्गलम्। हिरण्यस्तम्भसम्भूतिप्रख्यातपरमात्मने प्रह्लादार्तिमुषे ज्वाला नारसिंहाय मङ्गलम्। गरुडाद्रिगुहागेः गजकुण्डसरस्तटे हिरण्यस्थाण्वहङ्कारहारिसिंहाय मङ्गलम्। वारिजावारितभयैः वाणीपतिमुखैः सुरैः महिताय महोदार मालोलायास्तु मङ्गलम्। वराहकुण्डे मेदिन्यै वराहार्थप्रदायिने दन्तलग्नहिरण्याक्ष दंष्ट्रसिंहाय मङ्गलम्। गोभूहिरण्यनिर्विण्ण गोभिलज्ञानदायिने प्रभञ्जनशुनासीर रञ्जकायास्तु मङ्गलम्। भार्गवाख्यतपस्वीश भावनाभावितात्मने अक्षय्यतीरतीरस्थ भार्गवायास्तु मङ्गलम्। चतुराननचेतोऽब्ज चित्रभानुस्वरूपिणे वेदाद्रिगह्वरस्थाय योगानन्दाय मङ्गलम्। हाहाहुह्वाक्यगन्धर्व नृत्तगीतहृतात्मने भवहन्तृतटच्छत्रवटसिंहाय मङ्गलम्। भारद्वाजमहायोगी महापातकहारिणे तापनीयरहस्यार्थ पावनायास्तु मङ्गलम्। श्रीशठारियतीन्द्रादि योगिहृत्पद्मभानवे सर्वत्र परिपूर्णायाहोविलेशाय मङ्गलम्। मङ्गलाशासनमिदम् मानिवासमुनीरितम् महनीयम् पठन् शृण्वन् मङ्गलायतनम् भवेत्।